हरिः ॐ नमस्ते रुद्रमन्यवौतोतैखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनि तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसेः यामे कुं गिरिसन्तहस्तेभिवरस्तभे शिवां गिरित्रतां कुरु माहि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छ वदामसि यथा नः सर्वमि जगदयुक्षगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो देव्योऽभीकिक अहिंसर्वाञ्जं वयन्त सर्वास्य यातु धान्यो धराचेः पराशुभ असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसौ वेख गुहेड एमहे असौ वो स्रपते नीलग्रीवो विलोहितः उतेनं गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो ये अस्य सत्त्वान्नोऽहं तेभ्योऽकरं नमः।